नमो वेङ्कटेशाय। नमो वेङ्कटेशाय। नमो वेङ्कटेशाय। नमो वेङ्कटेशाय। नमो वेङ्कटेशाय। नमो वेङ्कटेशाय। ननाथो ननाथ सदा वेङ्कटेश स्मरामि स्मरामि हरे वेङ्कटेश। प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। नमो वेङ्कटेशाय। ॐ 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 नमो वेङ्कटेशाय। ॐ। ఓం నమో వెంకటేశాయ. శ్రీవారి కళ్యాణోత్సవం గృహస్థులందరూ సంకల్పం చెప్పుకోవాలండి. ముందుగా నేను చెప్పిన విధంగా తిరిగి చెప్పాను. శ్రీ గురుభ్యో నమః. శ్రియః కాంతాయ కళ్యాణ నిధయే నిధయేర్దినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ తే నమః. శ్రౌత స్మార్త ఆదికం కర్మ నిఖిలం येन सूत्रिदं तस्मै समस्त वेदार्थ विदे विकनसे नमः। श्रुति स्मृति नदीपूर्णं शास्त्रकल्लोल शङ्कुलं विष्णुभक्ति युदकं शुद्धं वन्दे श्री विकवं श्री गोविंद गोविंद गोविंद। अद्य श्री महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्री श्वेतवराहकल्पे वैवस्वत मन्वन्तरे कलियुगे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोः दक्षिणे पार्श्वे श्री आदिवराह क्षेत्रे वेंकटाचले श्री श्रीनिवासस्वामिनः दिव्यसन्निधौ कल्याणमण्डपे अस्मिन् वर्तमानेन व्यावहारिक चान्द्रमानेन आदि षष्ठी संवत्सराणां मध्ये शुभनक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां अस्यां शुभदिदौ श्री శ్రీనివాసస్వామినః ప్రీత్యర్థం మమ. ఇప్పుడు మీ యొక్క గోత్రము, మీ యొక్క పేరు, మీ భార్య పేరు, మీ పిల్లల పేర్లని, మీ కుటుంబ సభ్యుల పేరుని సహ కుటుంబంగా చెప్పుకోవాలి. మీ యొక్క కోరికలను, ప్రార్థనను మనసులో స్వామివారికి విన్నవించవలసినది. చెప్పండి. సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ఇష్టకామ్యార్థ సిద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వకార్య ఆనుకూల్య సిద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామినః కరుణ కటాక్ష వీక్షణ పరిపూర్ణ అనుగ్రహ సిద్ధ్యర్థం లోకక్షేమార్థం శ్రీభూమి నీల సమేతస్య శ్రీ శ్రీనివాసస్వామినః వైవాహిక కళ్యాణోత్సవం శ్రీ వైఖానస దివ్య ఆగమోక్త ప్రకారేణ అహం ఆచార్యముఖేన కారయిష్యే సర్వం శ్రీ శ్రీనివాసార్పితమస్తు. ఏడుకొండలవాడ వెంకటరమణ గోవింద. ओम नमो वेंकटेशाय। भगवान श्री वेंकटेश्वर स्वामी बालाजी कलयुग के प्रत्यक्ष देव, हम सबका कल्याण के लिए भगवान असीम कृपा करते हुए वैकुंठ से अपने पावन चरण इस पृथ्वी पर धरे हैं। उनका प्रथम चरण नारायणाद्रि में ही पड़ा। यह नारायणाद्रि तिरुमला पर्वत पावन हो गया। इसीलिए तिरुमला पर्वत पर प्रवेश करते ही चारों तरफ अलौकिक दिव्य वातावरण हमें महसूस होने लगता है। वहां अनेक प्रकार के उत्सव, कैंकर्य इत्यादि वैखानस आगमोक्त पद्धति के अनुसार संपन्न किए जाते हैं, जिससे कि हम भक्तों के मन में भगवान के प्रति श्रद्धा बढ़े और हम कृतकृत्य हो जाएं, कृतार्थ हो जाएं। भगवान श्री वेंकटेश्वर स्वामी बालाजी का यह शुभ विवाह भी एक प्रतिदिवस होने वाला उत्सव है, जिसे कल्याणोत्सव कहते हैं। यह उनका विवाह है माता श्रीदेवी एवं माता भूदेवी के साथ। इसका दर्शन करें और अपने पापों से मुक्त होकर पूर्णतः श्रद्धा युक्त होकर भगवान के चरणों में समर्पित हो। यह इस पावन दृश्य की के दर्शन करने से हम सार्थक हो सकते हैं। हमारा जीवन धन्य हो सकता है भगवान के दर्शन, भगवान के इस कल्याणोत्सव से उनका दर्शन अत्यंत ही पवित्र पावन। निरुपमकुणसिन्धुरनित्यलक्ष्मी समेतो निखिलनिगमवेद्योनिस्तुलो वेङ्कटेशः निजचरणसमर्ध्यासक्तभक्तौ गरक्षे निवसतु हृदये मे स्वाङ्घ्रिभक्तिं विदन्मन्। शुक्लां वरदरं विष्णुं चतुवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तयेत्। तदेव लग्नं सुजनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं तदेव लक्ष्मीपदे देङ्गृगं स्मरामि। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्भूति ध्रुवाणी द्रुमतिर्मम स्मृते सकलकल्याणपात्र जायते। पुरुषस्तमदन्नित्यं प्रजापि शरणं हरिं लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः। येषामिन्दे हृदस्यामो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूजो भूजो नमाम्यहं प्राणानायं या ॐ भूः। अद्य मया पूर्वोक्त एवं गुण विजयजन विशिष्टायामस्यां सुपदिदौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीखण्डकोटि ब्रह्माण्डनायकस्य श्रीभूमिनीलासमेत श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्तुतिपुण्याः वाचनं करिष्ये। आदौ निर्विघ्नेन पुरुषमावाप्यर्थं विश्वक्षेनाराधनं करिष्ये। कलशाराधनं दारातप्तसुतमानदेषु सरत्सरित्सु परिपूरितेषु अभोमृगण्डं प्रतिपादयिष्ये। ऋणोमि दत्ताकुं सुचरकुं सुचर्म इदमापश्वा शुभतमाश्यान्ता जाततमा शुभ शुभतमाः पूताः पूततमा पुण्या पुण्यतमा मेध्य मेध्यतमा अमृतामृतरसाः पूता ब्रह्म पवित्रेण सूर्यस्य एते शतं वरुणये यज्ञजाः पाशा वितताः पुरुत्राः तेभ्यो न इन्द्रस्य विदोत विष्णुर्विश्वे देव अमुञ्चन्तु मरुतस्वस्य। वरुणमावाहयामि, प्रचेतसमावाहयामि, रक्ताम्बरधरमावाहयामि, यादस्पतिमावाहयामि। वरुणाय नमः। इदमासनं वरुणाय नमः। पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि। वरुणाय नमः। पुण्यपुष्पैः पूजयामि। वरुणाय नमः। गुलोपहार निवेदयामि, ताम्बूलं समर्पयामि। वरुणाय नमः। सर्वोपचारान् समर्पयामि। सुप्रेत सुप्रसन्न वरदो भवतु। ओमाग्नेजोजस्माद्वदामहे त्वा विश्वे जदात्मन्महितो न शम्भो वैराजन्ते सुखदन्यदत्तां प्रैषामदीशो विबुधानामनादिः यामे सस्तान्दनिदान् ददातु। ओं भो विश्वक्षेणमावाहयामि, शान्तमावाहयामि, हरमावाहयामि, अमितमावाहयामि, नित्यानपायनमावाहयामि, तद्दक्षिणे सूत्रवतीमावाहयामि, वामे दिगामावाहयामि। विश्वक्षेणाय नमः। इदमासनम् विश्वक्षेणाय नमः। पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि। विश्वक्षेणाय नमः। पुण्यपुष्पैः पूजयामि। विश्वक्षेणाय नमः। गुलोपहार निवेदयामि, ताम्बूलं समर्पयामि। विश्वक्षेणाय नमः। सर्वोपचारान् समर्पयामि। सुप्रीत सुप्रसन्न वरदो भवतु। भवद्विरणज्ञः सुपुण्याहं करोमि। कुरुष्वा स्वस्तित प्रोक्षितमस्तु। अस्तु प्रजापति प्रयतां प्रयतां प्रजापतिः श्यां यन्तघोराणि श्यां यन्तपापाणि श्यां यन्त्वा एतयः शुभानि वर्तन्तां वर्तन्तां शुभानि। श्यां यन्तघोराणि श्यां यन्तपापाणि श्यां यन्त्वा एतयः शुभानि वर्तन्तां वर्तन्तां शुभानि। श्यां यन्तघोराणि श्यां यन्तपापाणि श्यां यन्त्वा एतयः शुभानि वर्तन्तां शुभानि। ओं मतो देवावन्तनो गितो विष्णुर्विजय पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानतदेपदं समूढमस्य भागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादा ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यति यतो व्रतानि पुष्पसे इन्द्रस्वयुज्यस्य कः तद्विष्णोः परमं पदकं तदा पश्यन्ति शूर्यः दिवेव चक्षुरादतं तद्विप्रासो विमण्यवो जागृवागुं तस्यमिन्दते विष्णोर्यत्परमं पदं भद्रं कर्णे विष्णुयावदेवाः भद्रं पश्ये माक्षपर्यतत्राः स्तरैरङ्गे सुष्ठुभागं सुस्तनोभिर्विषयमधिहितं यदायुः शतबिन्दरदो अन्त्यदेव यत्रा नश्चक्राचरसन्तनूना पुत्रासो यत्र पितरो भवन्ति मानव मज्जारी ऋषदा युद्गन्तो ओहो अतिथिर्झौरतिथिरन्तरिक्षम् अतिथिर्माता सविता अतिथिः पञ्चजना अतिथिर्जातमतिथिर्जनित्वं यत्पुण्यं नक्षत्रं तत्पट्कुर्वेदोपव्युषं यदा वै सूर्य उदेति अदनक्षत्रं यावत् तत्र सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावत् गुरुवेत्कारे स्यात् पुण्याः एव कुरुते। प्राणानायामस्यां सुपदितो श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्ग पुण्याः स्वस्तिं भवन्तो प्रवन्तो क्रमणे स्वस्ति वृद्धिं भवन्तो प्रवन्तो कर्मवृद्धिः समृद्धिः पुण्याहं समृद्धिः या भोजिष्ठामयोपवस्थानभोर्जेतदादन महेरणाजोपस्वतमोरदत्तस्य पादगते अनः कुशदेरव मातरः तस्मा अरङ्गमामवोजस्सक्षजाय जन्मध आपो जनगदाचनः। वरुणाय नमः। दिविश्रयस्वान्तरिक्ष पृथिव्याः सम्भव ब्रह्मवर्चसमसि ब्रह्मवर्चसायत्वा पवर्जनः पवित्रेण विचर्षणिः यः पोदासु पुनातुमा पुनन्तु मा देव जनाः पुनन्तु मनवोदय पुनन्तु विश्व आयुवः जातवेद पवित्रवद पवित्रेण पुनाहि मां शुक्रेण देवदीत्यते अग्ने कृत्वा कृतो कुम्भृणो यत्ते पवित्रमर्चषि अग्ने विततमः ब्रह्मदेन मुनीमहे उपाभ्यां देव सविदः ब्रह्मदेन विदामहे इदं ब्रह्म मुनीमहे वैश्वदेवे पुनते देव्यागाद् यस्ते भव्येस्तनव वेदमुट्टाः तया मदन्तस्य तमाद्येषु वजग्गुस्यां पदयोर्गीनां वैश्वानरो रश्मिभिर्मा पुनातु वादप्राणेणे श्रोमयो भूः द्यावा पृथिवी पयसापयोभिः तथावरे जग्निये मा पुनीतां। बृहद्भिस्तविदस्तृभिः परिषिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमाम् येन देवा पुनदा येनाभो दिव्यङ्गजः तेन दिव्येन ब्रह्मण इदं ब्रह्म पुनीमहे वैश्वदेवे पुनदे देव्यागाद् यस्यैव स्तनवो वेदवृष्णाः तया मदन्तस्य दमाद्येषु वजग्गुस्यामुपदयोर्गीनां वैश्वानरो रश्मिभिर्मा पुनादु वादप्राणेणे शिरोमयो द्यावा पृथिवी पकिसापयोभिः ततावरे यज्ञिये मा पुनीत बृहद्भिस्सविदस्तृभिः परिषिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमां येन देवा पुनदा येनापो दिव्यङ्गतः तेन दिव्येन ब्रह्मण वैश्वदेवे पुनदे देव्यागाद् यस्यै भव्येस्तनवो वेदपुट्टाः तया मदन्तस्थितमाद्येषु वजग्गुस्यां मुदयोर्गीनां तत्संयोरावृणीमहे गातुं जज्ञाय गातुं जज्ञपतये दैवे ए स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातुपेक्षितं सन्नोऽस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। प्राच्यां दिशि देवा ऋत्विजो मार्जयन्तां दक्षिणायां दिशि समासाः पितरो मार्जयन्तां प्रतीच्यां दिशि गृहाः पशवो मार्जयन्ताम् उदीच्यां दिश्या बवोषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायां दिशि यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्तामुदोदरादरैर्नागेभ्यो मार्जयन्ताम् वास्तोत्पदे प्रजजाने अस्मान् स्वावेशोहनमेवो भवानः हृत्ये न्यूनं प्रजदन्नोचितस्वाः सन्नयेत्वपदे चन्तुष्पदे अमीवः वास्तोत्पदे विश्वारूपाण्याविशन् सकासुते भयेदिनः। वरुणाय नमः विश्वक्षेणाय नमः पुनर्माद्यर्घ्यं समर्पयामि। वरुणाय नमः विश्वक्षेणाय नमः यथा सुखमदा स्नानं प्रवेशयामि क्षोभणार्थं क्षेमाय पुनरागमनाय च। ओम नमो वेंकटेशाय। भगवान श्री वेंकटेश्वर स्वामी बालाजी का यह पवित्र मनमोहक हृदयों में आनंद का संचार करने वाला यह कल्याणोत्सव, उनका विवाह माता श्रीदेवी एवं माता भूदेवी के साथ संपन्न किया जा रहा है। हमारे वैखानस आगमोक्त पद्धति के प्रकांड विद्वानों के द्वारा यथाविधि पूजन किया जा रहा है। अभी विश्वक्सेन महाराज की पूजा संपन्न हुई, जो कि भगवान के सर्वसेनाध्यक्ष हैं और भगवान के किसी भी उत्सव में निरीक्षण एवं सुरक्षा का दायित्व भगवान ने उन्हें ही दिया है, उन्हें नियुक्त किया गया है सुरक्षा सर्वोच्च सुरक्षा अधिकारी में। इसीलिए किसी भी उत्सव में भगवान विश्वक्सेन की पहले पूजा की जाती है। ब्रह्मोत्सव में भी उनकी शोभा यात्रा पहले निकाली जाती है, वे निरीक्षण करते हैं। विश्वक्सेन महाराज की पूजा के बाद वरुण की अभ्यर्थना हुई, भगवान वरुण देव की, और सभी पवित्र नदियों के जल को उस रजत पात्र में आह्वान किया गया। उसी जल से अब भगवान की सेवा होगी। अभी मिट्टी के पात्रों में नवधान्य डाले जा रहे हैं और इन नवधान्यों को अंकुरित होने के लिए इन मिट्टी के पात्रों में डाला जा रहा है। तुलसी पत्र एवं पुष्पों से आच्छादित करके इन्हें अंकुरण के लिए रखा जाएगा। इसे ही अंकुरार्पण कहा जाता है। यह अंकुरार्पण अति अनिवार्य कैंकर्य है। किसी भी उत्सव में अंकुरार्पण अति अनिवार्य माना गया है, क्योंकि कोई भी दैवी उत्सव अंकुरार्पण के बिना दैवी उत्सव नहीं हो सकता, वह प्रेताविष्ट हो जाता है। और अंकुरण के अनुसार ही भविष्य का समय भी निर्धारित किया जाता है। यदि अच्छे से अंकुरण होता है आने वाला समय भी अच्छा होगा। यदि सब अंकुरण में समस्याएं आती हैं तो आने वाले भविष्य में भी समस्याएं आएंगी। इस प्रकार से यह अंकुरार्पण का पवित्र कार्य अत्यंत महत्वपूर्ण है, महिमामय है। अब भगवान के इस कल्याणोत्सव में आगे के क्रम में भगवान को वर के रूप में रक्षाबंधनम बांधा जाएगा। हल्दी लगे पवित्र सूत्र से उनके हाथों में बांधे जाएंगे और माताओं के बाएं हाथों में भी रक्षा सूत्र बांधे जाएंगे। रक्षाबंधन पूजां च करिष्ये सुन्नो निदत्तान् तपसो निदत्तान् स्वयं प्रदक्षिणे स्वामी पुराय। ओं भो शेषमावाहयामि नागराजमावाहयामि सत्पुरुषमावाहयामि अनन्तमावाहयामि शेषाय नमः। इदमासनं शेषाय नमः। पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि शेषाय नमः। पुण्यपुष्पैः पूजयामि शेषाय नमः। ग्लोपहार निवेदयामि, ताम्बूलं समर्पयामि शेषाय नमः। सर्वोपचारान् समर्पयामि। ओम स्वस्ति नो ओम मिमीतामश्विना भगः स्वस्ति देव्यति नर्मणः स्वस्ति भूषासुरो स्वस्ति ध्यावा पृथिवी सुचेतुना स्वस्तये वायुरुपप्रभावहै सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्यासो उपमन्दनः विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसुरग्निस्वस्तये देवावद्भ्रुवस्वस्तये स्वस्ति नो रुद्रपार्थं मदः स्वस्ति मित्रावरुणा स्वस्ति भद्रे रेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदिते कृते स्वस्ति वन्तामनुचरेम सूर्या चन्द्रमसामिव पुनर्ददाज्ञादासन्दमेमहि स्वस्तैनन्द्राक्यमरिष्टनेमिर्महद्बोधं वायुसं देवतान् ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं शुभगुं शुभम्। ओम नमो वेंकटेशाय। भगवान श्री वेंकटेश्वर स्वामी को वर के रूप में यह रक्षाबंधन बांधा जाएगा। उनका विवाह हो रहा है माताओं के साथ, जगन माताओं के साथ, माता श्रीदेवी एवं माता भूदेवी के साथ। प्रतिदिन यह विवाह होता है 12 बजे दोपहर को तिरुमला के पावन पर्वत पर, और उसका सीधा प्रसारण आपको दिखाया जाता है श्री वेंकटेश्वर भक्ति चैनल SVBC के माध्यम से, जिसका संचालन तिरुमला तिरुपति देवस्थानम यानी कि TTD द्वारा किया जाता है। यह अत्यंत ही पुण्यप्रद महिमामय कल्याणोत्सव अत्यंत ही महत्वपूर्ण है हमारे जीवन में। इसका दर्शन करने से हमारा पूर्ण कल्याण हो सकता है, ऐसी मान्यता है भक्तों की। हमारा ही नहीं, हमारे साथ 21 पीढ़ियों का इसमें कल्याण हो जाता है। हमसे पहले जो गुजर चुकी हैं 10 पीढ़ियां, हमारे पूर्वज, वो किसी भी योनि में हो उनका वो कल्याण तर जाएंगे, और आने वाली जो पीढ़ियां 10 हैं उनका कल्याण भी हो जाएगा, और हमारी वर्तमान जो पीढ़ी है इसका पूरा कल्याण हो जाएगा। इस प्रकार से यह भगवान का अत्यधिक महत्वपूर्ण अनिवार्य कैंकर्य रक्षाबंधनम का कार्य चल रहा है। यथा योग्य यथा विधि पूजन किया जा रहा है अर्चक स्वामी द्वारा भगवान का। अब उनको रक्षाबंधनम बांधा जाएगा। भगवान की भक्ति के लिए सर्वप्रथम हमें यह देखना है कि भक्ति कैसे करनी चाहिए। हमारे देश में जगह जगह भक्ति का माहौल दिखाई पड़ता है। हर शहर, हर मोहल्ले, यहाँ तक कि हर घर घर में मंदिर है। लेकिन भ्रष्टाचार, पापाचार, अतिचार, अनाचार भी चरम पर हैं। इसका कारण क्या है? इसका कारण है इतनी भक्ति के बावजूद भी हम सब जो है एक दूसरे से काम, क्रोध, लोभ, मोह, मद के वशीभूत होकर हम एक दूसरे से घृणा कर रहे हैं, सिर्फ अभिनय कर, और इस प्रकार से हम इस माया के चक्र में फंस चुके हैं। ये देखिए, भगवान के हाथों में यह पवित्र रक्षाबंधनम बांधा जा रहा है। भगवान आशीर्वाद से देखिए कितना सुंदर स्वरूप भगवान वेंकटेश्वर स्वामी बालाजी का, मलियप्पा स्वामी कहे जाते हैं। यह उत्सव मूर्ति अब दो और रक्षाबंधनम लेकर अर्चक स्वामी माताओं के समक्ष उपस्थित हो रहे हैं। अब दोनों जगन माताओं, माता श्रीदेवी एवं माता भूदेवी के हाथों में ये रक्षाबंधनम बांधे जाएंगे। हमारे देश में जगह जगह भक्ति का माहौल दिखाई पड़ता है। हर शहर, हर मोहल्ले, यहाँ तक कि हर घर घर में मंदिर है, लेकिन भ्रष्टाचार, व्यभिचार, पापाचार, अनाचार भी चरम पर हैं। इसका कारण क्या है? इतनी भक्ति के बावजूद भी हम लोग सब पापों से घिरे हुए हैं, अशांत हैं। इसका कारण है कि अधिकांश लोगों को मालूम ही नहीं है कि भक्ति किसे करना है और भक्ति से क्या होगा। भक्ति, लोग सोचते हैं कि हाथों से आरती कर देना, आंखों से दर्शन कर लेना, भगवान के नाम का श्रवण कर लेना, कानों से, मुंह से उनका कीर्तन करना ही भक्ति है। नहीं नहीं, ऐसा नहीं है। भक्ति केवल मन से करनी है। ये सब ठीक है, हाथों से आंखों से दर्शन करना, ये सब सहायक हैं भक्ति में। वास्तविक भक्ति तो स्मरण ही है। इस प्रकार से भगवान का स्मरण करते रहें, उनकी महानता को हमेशा अपने हृदय में विचार करते रहें। ये देखिए, रक्षाबंधनम बांधा जा रहा है। माताओं के बाएं हाथ में। मन एव मनुष्याणाम कारणम बंध मोक्षयो, बंधाय विषया संगो मुक्तिये निर्विषयम मनः। अमृत बिंदु उपनिषद का यह श्लोक हमें बता रहा है कि मन एव मनुष्याणाम कारणम बंध मोक्षयो। मन से ही हम बंधन में बनते हैं और मन से ही हम मोक्ष भी प्राप्त कर सकते हैं। इसलिए केवल स्मरण भक्ति सर्वश्रेष्ठ मानी गई है। भगवान का स्मरण करते रहें। कीर्तन, आरती इत्यादि करते समय हो सकता है हमारा मन और कहीं चला जाए तो उसका कोई फल नहीं मिलेगा, लेकिन अगर मन आपका भगवान की ओर लगा हुआ है तभी वह भगवान को ग्राह्य होगी और वे कृपा करके आपको आनंदित कर देंगे। मनुष्य या किसी भी जीव का उद्देश्य क्या है? वह केवल आनंद चाहता है। हम सब बचपन से आनंद के लिए ही प्रयास रहे हैं। बच्चा जब पैदा होता है, शिशु भी भूख लगती है, रोता है और उसे दूध मिल जाए या आहार मिल जाए तो वह शांत हो जाता है। वह दुख नहीं चाहता, वह सुख चाहता है। हर कीट पतंग, सभी पशु, सभी जो है आनंद ही आनंद चाहते हैं, वे दुख नहीं चाहते। अर्चक स्वामी के हाथों, दाएं हाथ में भी यह रक्षाबंधनम बांधा गया, जिससे कि वे इस पवित्र कल्याण को भगवान परमपिता महाविष्णु के अवतार परब्रह्म भगवान श्री वेंकटेश्वर स्वामी बालाजी के विवाह उत्सव को, कल्याणोत्सव को निर्बाध गति से संपन्न कर सकें, बाधा रहित होकर के माता श्रीदेवी एवं माता भूदेवी के साथ। यह पवित्रतम कल्याणोत्सव हम सब श्रद्धा, भक्ति, आस्था से देखें और अपना जीवन कृतार्थ करें। भगवान का यह आशीर्वाद हमें प्राप्त होता रहे। हमारे जीवन में यह एक वरदान के रूप में से। चंद्रमावाहयामि सोमाय नमः। इदमासनं ब्रह्मसोमाय नमः। पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनं समर्पयामि ब्रह्मसोमाय नमः। पुण्यपुष्पैः पूजयामि ब्रह्मसोमाय नमः। गुलोपहार निवेदयामि, ताम्बूलं समर्पयामि ब्रह्मसोमाय नमः। सर्वोपचारान् समर्पयामि, ब्रह्मन् प्रोक्षिष्यामि, सोम प्रोक्षिष्यामि, प्रोक्षयज्ञं देवतामृतयत्वन्नागस्य पृष्ठे यजमानोऽस्तु। सप्तऋषेणागं सुकृतां यत्र लोक तत्रैमग्नं यजमानं च देहि। ओं प्रोक्ष सोम प्रोक्षिष्यामि, प्रोक्षयज्ञं देवतामृतयत्वन्नागस्य पृष्ठे यजमानोऽस्तु। सप्तऋषीणागं सुकृतां यत्र लोक तत्रैमग्नं यजमानं च देहि। ओं प्रोक्ष पात्राधाधावमादाय पवित्रे एस्तो वैष्णव्येस्तो जज्ञये एस्तो वाजभूतेस्तो विष्णो मनसा भूतेस्तो जज्ञस्य पावनेस्तः। दिवेत्वा अंतरिक्षायत्वा पृथिव्यैत्वा पोषायत्वा स्वाहा देवेभ्यः आदित्यव्यञ्जनमसि। पश्चिमतो विष्णोस्तोपोऽसि, दक्षिणतो विष्णोस्तोपोऽसि, उत्तरतो विष्णोस्तोपोऽसि, प्राच्यां विष्णोस्तोपोऽसि। श्रुतासि घृतासि ध्रुवासि तरुणासि विष्णुमावाहयामि, महाविष्णुमावाहयामि, सदा विष्णुमावाहयामि, व्यापिनारायणमावाहयामि, ब्रह्मं प्रणेश्य यजमानवाचं यच्च सोम प्रणेश्यामि यजमानवाचं यच्च प्रणयज्ञं देवतावर्तयत्वन्नागस्य पृष्ठे यजमानोऽस्तु। सप्तऋषीणागं सुकृतां यत्र लोक तत्रैमग्नं यजमानं च देहि। ॐ प्रणय कोपो यनत्को सवो यनत्को सव्यशन्तान् विषः पात्राणि देव यज्ञायि, सव्यशन्तान् विषः पात्राणि देव यज्ञायि। दक्षिणपणदौ ब्राह्म्येन तीर्थेन प्रजापतिमावाहयामि, इन्द्रमावाहयामि, अग्निमावाहयामि, सोममावाहयामि, अग्निमावाहयामि, सोममावाहयामि, अग्निसोममावाहयामि, प्रजापतिमावाहयामि, ब्रह्माणमावाहयामि, वसूनावाहयामि, मरुतानावाहयामि, रुद्रानावाहयामि। अपो उपस्पृश्य श्रीविष्णुमावाहयामि, बृहस्पतिमावाहयामि, मित्रमावाहयामि, वरुणमावाहयामि, आदित्यानावाहयामि, अश्विनमावाहयामि, पूषणमावाहयामि, कक्षमावाहयामि, कक्षदेवतसोममावाहयामि, औपासरज्ञमावाहयामि, यज्ञदेव विश्वान् देवानावाहयामि, सर्वदेवानावाहयामि। आद्यभागे प्रजापतये जुष्टनिर्वपामि, इन्द्राजुष्टनिर्वपामि, अग्ने जुष्टनिर्वपामि, सोमाजुष्टनिर्वपामि, अग्ने जुष्टनिर्वपामि, सोमाजुष्टनिर्वपामि, अग्नि सोमाभ्यागुष्टनिर्वपामि, प्रजापतये जुष्टनिर्वपामि, ब्रह्मणे जुष्टनिर्वपामि, वसुभ्यो जुष्टनिर्वपामि, रुद्रेभ्यो जुष्टनिर्वपामि। अपोपस्पृश्य श्रीविष्णवे जुष्टनिर्वपामि, बृहस्पतये जुष्टनिर्वपामि, मित्राय जुष्टनिर्वपामि, वरुणाजुष्टनिर्वपामि, आदित्येभ्यो जुष्टनिर्वसुभ्यागुष्टनिर्वपामि, पूष्णे जुष्टनिर्वपामि, कक्षाय जुष्टनिर्वपामि, कक्षदेवत सोमाजुष्टनिर्वपामि, औपासज्ञाजुष्टनिर्वपामि, ज्ञदे विश्वेभ्यो देवेभ्यो जुष्टनिर्वपामि, सर्वदेवेभ्यो जुष्टनिर्वपामि। आद्यन्त प्रतिष्ठयामि, चिरुन्द्र प्रतिष्ठयामि, यज्ञे ज्योतिरसि समिति स्वाहा। अमृतुणमसि वारुणमसि अंतरितकं रक्ष अंतरिता अरातयः प्रत्युष्टकं रक्ष प्रत्युष्ट अरातयः दिक्पति स्वापुना त्वच्चित्रेण पवित्रेण वस सूर्यस्य रश्मिभिः स्वाहा। वाक्पति स्वापुना त्वच्चित्रेण पवित्रेण वस सूर्यस्य रश्मिभिः स्वाहा। देवस्वापुना त्वच्चित्रेण पवित्रेण वस सूर्यस्य रश्मिभिः स्वाहा। कलशं पूर्णा समितो गृहीत्वा मूलाज्ञाकृतं स्पर्शयित्वा अभ्यर्च अक्षत आध्या चरुभिः। इंद्राय नमः, अग्नये नमः, यमाय नमः, निरुतिगे नमः, वरुणाय नमः, वायवे नमः, कुबेराय नमः, ईशानाय नमः, अग्नये नमः, जातवेदसे नमः, सहोदसे नमः, अचिराप्रवे नमः, विसर्पिणे नमः, अग्निपुरुषाय नमः। अदितेनु मन्यस्व, नमतेनु मन्यस्व, सरस्वतेनु मन्यस्व, देवसवितत्सुभा। ब्रह्मन् सोमुत्तमादास्वा आदस्वा समेदय स्वाहा। आगार मुहूर्तस्मुहूर्तोऽस्तु परिधीन् स्पृष्ट्वा वाजुब्जादाग्नेयान्तं प्रजापतये स्वाहा। नैऋत्यादीशानान्तं इन्द्राय स्वाहा, अग्नये स्वाहा, सोमाय स्वाहा, अग्नि सोमाभ्यागु स्वाहा, प्रजापतये स्वाहा, ब्रह्मणे स्वाहा, रुद्रेभ्य स्वाहा। अपोपस्पृश्य श्रीविष्णवे स्वाहा, बृहस्पतये स्वाहा, मित्राय स्वाहा, वरुणाय स्वाहा, आदित्येभ्य स्वाहा, स्विभ्यागु स्वाहा, पूष्णे स्वाहा, कक्षाय स्वाहा, कक्षदेवत सोमाय स्वाहा, औपासरज्ञाय स्वाहा, यज्ञदेवेभ्यो देवेभ्य स्वाहा, सर्वदेवेभ्य स्वाहा। चिरं सहस्राघ्रेत्मातिर्जुहोति। ओम भू स्वाहा, ओम भुव स्वाहा, ओम सुव स्वाहा, ओम भूर्भुव सुव स्वाहा। अधिधेन्वमग्गुस्तानवदेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवतविद प्रासावीः प्राणानायामस्यां सुपतितौ श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकन्माङ्गोपासनाख्यो मंत्रलोपे क्रियालोपे द्रव्यलोपे कालविपर्यासे कर्मपर्यासे न्यूनाद्रक् सर्वदोष प्रायश्चित्तार्थं। अतो देवादिवट् होष्ये अतिथेन मन्यस्व नमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवित ओम मतो देवावन्दनो यतो विट्टर्वचक्रमे पृथिव्या सप्तदामि स्वाहा इदं विट्टर्वचक्रमे त्रयपदं समो नमस्य भागं सुरे स्वाहा त्रीणि पदावचक्रमे विट्टर्गोपादाभ्यः ततो दर्भाणि धारयन् स्वाहा विष्णो कर्मान् पुस्कत यतो व्रतानि पुष्पते इन्द्रस्य यज्ञस्य गा स्वाहा तद्विष्णो परमं पदकं तदा पश्यन्ति शौर्यः दिवेव दक्षिणात् दग्ध स्वाहा तद्विप्रासो पञ्चमो जागृमागुं सस्यमिन्दते विष्णोर्यत् परमं पदग्ध स्वाहा ओं भू स्वाहा ओं भुव स्वाहा ओगुं शुभ स्वाहा ओं भूर्भुवः स्वाहा अधिधेन्वमग्रस्तानमदेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवदविद प्रासावीः। మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మంచి చేయవలదా? మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా. తలమోచి ఎవ్వరైనా తమవారైనా వారిని పిలువక తాము తామె పెండ్లాడేరా. తలమోచి ఎవ్వరైనా తమవారైనా వారిని పిలువక తాము తామె పెండ్లాడేరా. అలరి శ్రీ వెంకటేశాడకు మము రప్పించి వలసినట్టు గరుడ ధ్వజమెత్తవయ్యా. మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా. చెంది ఊడిగపువారు సేవ సేయకెవ్వరై అందముగా ఏగు పెండికి అంగమించేదా. చెంది ఊడిగపువారు సేవ సేయకెవ్వరైనా అందముగా ఏగు పెండికి అంగమించే అందపు శ్రీ వెంకటేశాడకు మమ్ము రప్పించి అందులతో నిట్టే తిరువీధులేగవయ్యా. మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత సేయమయ్యా. పేరుకొని తమ వద్ద వేరటాండ్లు పొడగా ఆడకున్న సంతసమౌన. పేరుకొని తమ వద్ద వేరటాండ్లు గాను అరెకు పెండ్లాడకున్న సంతసమౌన. ఈ రీతి శ్రీ వెంకటేశ ఇద్దరు మము రప్పించి ఆరితేరి పువ్వమును అవధరించరయ్యా. మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఎడమ మన్నించి ఇంత చేయవయ్యా. మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా. శ్రీలక్ష్మీ వల్లభారంభాం విఘ్నో మునిమధ్యమాం అస్మదాచార్య పర్యంతాం వందే గురు పరంపరాం. अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्यात् परिमितशक्त्या प्रियमाणस्य महाजलोकस्य मध्ये परिभ्रममाणः नामनेककोटिब्रह्माण्डानाम्येकतमे पृथिव्यप्तेजो वायुव्राकाशहङ्कार महदव्यक्ताख्य सप्तावृणैरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्ति श्रीवराह कूर्मानन्ताष्ट दिग्गजो प्रपतिष्ठितान अतल वितल सुतल तलातल रसातल महातल पातालाख्य सप्तलोकानाम् ऊर्ध्वभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानामधो भागे महानालायमानस्य फणिधारस्य तेजस्य सहस्रफणाफणिमण्डलमण्डिते ऐरावत पुण्डरीक वामन कुमुदाञ्जन पुष्पदन्त सार्वभौम अष्टदिग्दण्डि सुण्डाद्दण्डोद्दम्बिते अमरावते तेजोवते संयमनि रक्षोवते गन्धवत्तिलकावते यशोवते त्वष्टदेवपुरे इन्द्राग्नेयनिमृतवर्णवायुकुबेर ईशानाख्य अष्टलोकपालक परिपालिते लोकान् लोकान् चलवलयिते लवणेक्षुरासर्भिर्दधिक्षेर शुद्धोदकाख्य सप्तान्न परिवृते जम्बो ब्लक्ष कुशक्रौञ्च शाकशाल्मणि पुष्कराख्य सप्तद्वीपद्वीपिते माहेन्द्रमलय मद्वृक्षदिन्द्यपारियात्राख्य सप्तकुरुपर्वत विराजिते भारतकं पुरुष हरिरावत भद्रास्वकेतुमाला हिरण्यकरमणकुकुरुवर्षाक्रम वृषाणां मध्ये भरतवर्षे भरतखण्डे महासरोरुहाकार 50 कोटि योजन विस्तीर्ण भूमण्डले लक्षयोजन विस्तीर्ण जम्बूद्वीपे दण्डकारुण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवन्ते कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे कृष्णा कावेर्योर्मध्यप्रदेशे आदिवराह क्षेत्रे वेङ्कटाचले सकलदेवता सन्निधौ सकल जगत्त्रष्टुः प्रार्थयद्विमनो ब्रह्मणो द्वितीय परार्धे प्रथमवर्षे प्रथमपक्षे प्रथमेहनि द्वितीयाजामे एजन्मनि च पर्यन्तं बाल्य यौवन कौमार वार्धकेषु रहसि प्रकाशे च आवृत्तनावृत्त महापातकादि समस्त दुर्दक्षयार्थं दशपूर्वेषां दशापरेषां मध्वंश्यानां मातृवंश्यानां सर्वेषां पितॄणां च कुम्भे पाकलोकित दामादिपसङ्गातः कालसूत्रादि वेदेभ्यो महाघोरेभ्यो नरकेभ्यः वृत्तैस्थले सूर्यमण्डलपर्यन्तम् आमोद प्रमोद संमोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्यमिति चतुर्विधमोक्षबलसिद्ध्यर्थं श्रीलक्ष्मीनारायण प्रीत्यर्थं भृगुमरीचत्रकस्यपादिभिः कोटिचातुर्लक्षप्रणानेन दिव्यवैदिकविधानेन नानाविधशास्त्रोक्तमार्गेण वेदोक्तप्रकारेण विघनसोक्तप्रकारेण हेमाद्रकन्यादानफलावाप्त्यर्थं कन्यादानं करिष्ये। अस्य श्रीमदादिनारायणस्य अनेककोटि ब्रह्माण्ड नायकस्य अनन्तकल्याण गुणगणक गाम्भीर्यस्य दिव्यमङ्गल विग्रहस्य शङ्खचक्रगदा पद्माङ्कित कोटिसूर्य प्रकाशस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैगानस भगवस्यास्त्रोक्तमार्गेण आङ्गीरस बारस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य पञ्चविधव्योः प्रवर्तमानस्य परतद्विभवव्योहन्तर्यामि अर्चावतारस्वरूपस्य श्रीमहाविष्णोः प्रोप्त्रे आङ्गीरस बारस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृतिस्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयोक्षादिवसात् उत्पस्थितलयकारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राय आङ्गीरस बारस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवतानिकुटमकुटमनिगण विजृम्भित पादारविन्दस्य श्रीमहाविष्णोः आदिनात्मनः पुत्राय आङ्गीरस बारस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केजूर दिव्याभरण भूषिताय दिव्य कौस्तुभालङ्कृताय दिव्य पीताम्बरधराय दिव्यमाल्योशोभिताय प्रपन्न पारिजाताय निजावताराय स्वर्णगरुड वाहनारूढाय अचिन्त्यात्मक नित्य यौवन स्वभाव तेजो रत्नाकराय अखिल शाखाध्यायिनो अखिल लोक पवित्र गोत्राय श्रवण नक्षत्रे मकर रासौ जाताय श्री श्रीनिवास स्वामी परब्रह्मणे वराय ऋग्यजुश्यामाद्रवण सकल वेदाध्यायिनी भार्गवत्योनौप्यमान और्ववेन्द्र पञ्चार्षेय प्रवरान्त भार्गवस गोत्रोद्भवीं सर्वालङ्कारपदीं सुराङ्गना संसेवित पादारविन्द। శ్రీ మహావిష్ణోః వక్షస్థల నివాసిని ఆనందగుణాత్మిక మూల ప్రకృతి రూపాం ఉత్తర ఫల్గుని నక్షత్రే కన్యా రాసో జాతాం ఇమాం శ్రీదేవీ నామ్నీం కన్యాం వృణీమహే వృణీత్వం దాస్యామి. ఋగ్యజుశ్యామాధర్వణ సకల వేదాధ్యాయిని కాశ్యపావత్సారణే ధ్రువత్రయారుషేయ ప్రవరాన్విత కాశ్యపజగోత్రోద్భవీం సర్వాలంకారవదీం సురాంగనా సంసేవిత పాదారవింద శ్రీ మహావిష్ణోః అత్యంత మనోహరీం అత్యంత సౌందర్యవతీం రేవతీ నక్షత్రే మీనరాసో జాతాం కశ్యప ప్రజాపతే సంకల్పతనయాం ఇమాం భూదేవీనాంనీం కన్యాం వృణీమహే వృణీత్వం దాస్యామి. కన్యాం కనక సంపన్నా కనకాభరణైర్యుతాం దాస్యామి విట్టవేదుభ్యం బ్రహ్మలోకచికీర్షయేత్. కన్యాం స్ఫలంకృతాం సాధ్వీం సుశీలాయ సుమేధసే ప్రగతోహం ప్రగత్యామి ధర్మకామార్థ సిద్ధయేత్. విశ్వంబర సర్వభూత సాక్షిణ్య సర్వదేవతాః ఇమాం కన్యాం ప్రదాస్యామి ప్రీణాదు కమలాపతిః. కన్యాదాన ముహూర్తస్సు ముహూర్తోస్తు సుప్రతిష్ఠితమస్తు శుభగుం శుభం. ओम नमो वेंकटेशाय। भगवान श्री वेंकटेश्वर स्वामी बालाजी का यह शुभ विवाह, जिसे हम कल्याणोत्सव के रूप में मनाते हैं, इसमें कन्यादान की अत्यंत पवित्र कैंकर्य संपन्न हुआ। इस कन्यादान को अन्नमाचार्य महाराज के ही वंशज संपन्न करते हैं। अन्नमाचार्य महाराज ही वे भक्त हैं, हरिसंकीर्तनाचार्य हैं, जिन्होंने 15वीं शताब्दी में इस कल्याणोत्सव का शुभारंभ किया था। आज भी लगभग 600 वर्षों के पश्चात भी यह विवाह भगवान का कल्याणोत्सव निर्बाध गति से चल रहा है। यह भगवान की असीम कृपा ही मानी जाएगी। हे भगवान, अब देखिए ये परम पवित्र मंगल सूत्र जगन माताओं को बांधे जाने वाले ये प्रक्षालित किए जा रहे हैं पवित्र जल में। इस पवित्र जल का आह्वान विश्वक्सेन महाराज की पूजा के समय रजत पात्रों में सभी पवित्र नदियों के जलों को आह्वान किया गया था। वरुण देव की अभ्यर्थना के बाद इसी जल से भगवान की सेवा हो रही है। अब मंगल सूत्रों को प्रक्षालित किया गया है अर्चक स्वामी द्वारा। इन्हीं दोनों मंगल सूत्रों को दोनों जगन माताओं को बांधा जाएगा भगवान की ओर से। भगवान श्री वेंकटेश्वर बालाजी परब्रह्म महाविष्णु के अवतार वेंकटेश्वर बालाजी का यह परिणय लीला है, उनकी यह लीला ही है। वे अत्यंत कृपा से हम सब से यह सेवा ले रहे हैं जिससे कि हमारा कल्याण हो जाए। अनादि अनंत विश्व की रचना परमात्मा ने कुछ ऐसे की है कि अनंत जीवों का स्वभाव स्वरूप सब कुछ अलग अलग है। किसी के हस्त की रेखाएं नहीं मिलती, किसी के अंगूठे का निशान नहीं मिलता, सबका अलग अलग स्वरूप है। रेत के दो कण एक जैसे नहीं रहते, कोई न कोई अंतर भगवान ने वहां पे बना दिया है। यह देखिए अद्भुत कलाकार हैं भगवान। लेकिन इन सब में एक भाव समान रूप से है, वह है सभी आनंद चाहते हैं, कोई दुख नहीं चाहता। कोई कीट पतंग पशु नर नारी जो भी है, सबको आनंद ही चाहिए, उन्हें अपने मन मुताबिक अनुकूलता ही चाहिए। दुख कोई नहीं चाहता, चाहे किसी भी प्रकार हो, सात्विक हो, राजसिक हो, तामसिक हो, जीव आनंद ही चाहता है। इसलिए इस संसार में सभी सांसारिक वस्तुओं में आनंद हम ढूंढ रहे हैं और तात्कालिक रूप से क्षणिक आनंद मिल भी जाता है, लेकिन अंततः वह दुख में ही परिवर्तित हो जाता है। हमें किसी वस्तु की आवश्यकता है, वह मिल जाता है, हमें आनंद प्राप्त हो जाता है, लेकिन कुछ समय के बाद वह वस्तु निरर्थक हो जाती है। जैसे हमें भूख लगी, भोजन आया, स्वादिष्ट भोजन हम करने लगे। और जब जैसे ही क्षुधा शांत हुई, भूख मिट गया, वह भोजन हम ग्रहण नहीं कर सकते, उसके बाद वह निरर्थक हो जाता है। इस प्रकार से संसार की हर वस्तु का यही हाल है। इसीलिए महात्माओं ने, स्मृतियों ने, श्रुतियों ने हमें बताया है कि केवल भगवान की भक्ति से ही ऐसा आनंद प्राप्त होगा जो कभी समाप्त नहीं होगा। और भगवान की भक्ति ही बढ़ानी है हमें अनन्य भाव से, नित्य निरंतर। अनन्य मतलब और कोई नहीं, इस संसार के किसी भी माँ बाप, भाई बहन, पति पत्नी, संतान, किसी से कोई मोह मत रखो, केवल कर्तव्य भाव से करते जाओ, क्योंकि कोई भी कभी भी बिछड़ जाएगा। हम अकेले ही आए थे, अकेले ही रहेंगे। हमारी आत्मा है, हम आत्मा हैं। अनेक जन्म हम ग्रहण कर चुके हैं, अनंत जन्मों में अनादिकाल से हम भटक रहे हैं विभिन्न योनियों में, और अनंत पाप कर चुके हैं हम, अनंत पुण्य भी कर चुके हैं। यह संसार भगवान का एक कारागार माना जाता है। यहाँ पर सभी जीवों को रखा जाता है और उसे पुनः पुनः अवसर प्रदान किया जाता है कि तुम अपने कर्मों से भगवान की भक्ति करो और भगवान की कृपा प्राप्त करके तुम्हें अवसर दिया जा रहा है कि तुम इस योनियों के चक्र से, इस 84 लाख योनियों के पुनः पुनः जन्म लेने के चक्र से विमुक्त हो जाओ। पुनरपि मरणम पुनरपि जननम पुनरपि माता जठरे शयनम। आदि शंकराचार्य ने कहा था कि पुनः पुनः जन्म लेना, पुनः पुनः माता के गर्भ में सोना, यही हम लोग का काम है और यही कर रहे हैं, भटकते चले जा रहे हैं और इस संसार में ही हम आनंद ढूंढ रहे हैं, जबकि इस संसार में आनंद है ही नहीं, किसी के पास आनंद नहीं है। हम सोचते हैं माँ बाप, भाई बहन, पति पत्नी, संतान, पद प्रतिष्ठा, धन इत्यादि में आनंद है, लेकिन नहीं है। यह हमने देखा है, हमसे पहले कई पीढ़ियां गुजर चुकी, बड़े बड़े राजा महाराजा, प्रधानमंत्री, राष्ट्रपति, कलेक्टर भी बन गए, जज बने, बड़े बड़े पदों पे रहे, लेकिन उन सब का क्या हुआ? अंततः मौत उन्हें ले गई और उनका नाम निशान मिट गया। हमारा भी इसी प्रकार से यह जीवन लीला समाप्त हो जाएगी और हम वैसे ही रह जाएंगे। इसलिए सभी कहते हैं कि भगवान का स्मरण करते रहो, वे ही तुम्हें स्थायी आनंद दे देंगे और तुम एक आत्मा हो, आत्मा आत्मस्वरूप में तुम आनंद ही आनंद लेते रहोगे और सदा सदा के लिए आनंदित हो जाओगे। फिर भगवान के शरण में चले जाओगे और तुम्हें कभी कुछ दुख नहीं होगा। प्रजापतिः सोमगुं राजानमसृजताम् त्रयो वेदा अन्वसृज्यन्ताम् प्राणहस्ते कुरुता अतः सीता सावित्रीं माङ्गल्यं तन्तुनानेन लोकरक्षणहेतवे कण्ठे बध्नानि सुभगे वन्देव शरदां शतम्। श्रीदेव्यै नमः। माङ्गल्यधारणं करोमि। प्रजापतिः सोमगुं राजानमसृजताम् मन्त्रयो वेदा अन्वसृज्यन्ताम् प्राणहस्ते कुरुताम् अतः सीता सावित्रीं माङ्गल्यं तन्तुनानेन लोकरक्षणहेतवे। కంఠే బధ్నాని సుభగే వందేవ శరదాం శతం. భూదేవ్యై నమః. మాంగళ్యధారణం కరోమి. మాంగళ్యధారణ ముహూర్తస్సు ముహూర్తోస్తు సుప్రతిష్ఠితమస్తు శుభగం శుభ. ఎట్టుగూడి పెండ్లి యోగమిద్దరికీ నీ వేళ. ఎట్టుగూడి పెండ్లి యోగమిద్దరికీ నీ వేళ. అట్టే అట్టే లక్ష్మీ నారాయణ యోగము. అట్టే లక్ష్మీ నారాయణ యోగము. ఎట్టుగూడి పెండ్లి యోగమిద్దరికీ నీ వేళ. అట్టే లక్ష్మీ నారాయణ యోగము. అట్టే లక్ష్మీ నారాయణ యోగము. ఉపాసనాఖ్యో ప్రధాన హోమం కరిష్యేతి తేన మన్యస్వ హనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవతవిద ప్రసుభ చిత్తం జస్వా చిత్తి జస్వా ఆకోదం జస్వా ఆకోది జస్వా విజ్ఞానం జస్వా విజ్ఞానం జస్వా మన జస్వా చక్రే జస్వా పూర్ణమాద తదంతరం జస్వా ఓం భూస్వా ఓం భువస్వా ఓం శుభస్వా ఓం భూర్భువస్వస్వా అదితేన్వమగ్గుస్తానుమతేన్వమగ్గుస్తా సరస్వతేన్వమగ్గుస్తాః దేవతవిద ప్రాసావీః ప్రాణానాయం జామస్యాం సుపతిదో శ్రీనివాసస్వామినः వైవాహికోత్సకర్మాంగోపాసనాఖ్యో లాజహోమం కరిష్యే అదితేన మన్యస్వ నమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిత ప్రచుభ హిమాలయాచారమిత్యపి కార్యా. ఇమాం లాచానావపామి సమర్థకరణాన్ మమ యుజ్యంజదం వదనాత్ తదగ్నిరణుమంజదాం యన్నాతృపప్రోతేజ్ఞౌ లాచానావపంతే దీర్ఘాయురస్తు మే పదరేదంతాం జ్ఞాతయో మమ స్వాహ. ఇమాం లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం జగం వదనాత్ తదగ్నిరణమన్యదాం యన్నాద్రుపబ్రూతేజ్ఞో లాజానావపంతే దీర్ఘాయురస్తు మే పదిరేదంతాం జ్ఞాతజో మమ స్వాహ. ఇమాం లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవదనాత్ తదగ్నిరణమన్యదాం యన్నాద్రుపబ్రోదేజ్ఞౌ లాజానావపంతే దీర్ఘాయురస్తు రేపతిరేదంతా జ్ఞాతజో మమ స్వాహ. ఓం భూ స్వాహ, ఓం భువ స్వాహ, ఓం శుభ స్వాహ, ఓం భూర్భువ స్వ స్వాహ. అధిదేన్వమగ్గుస్థానమదేన్వమగ్గుస్థాదరస్మదేన్వమగ్గుస్థాహ దేవతవిధ ప్రాసావేహి ప్రాణాయాం స్యాం స్వదిదో శ్రీవాదస్వామినః వైవాహికోత్సకర్మాంగ ఉపాసనాక్తో సర్వదోష ప్రాయశ్చిత్తార్థం అతో దేవాది విష్ణుం హోష్కే అధిదేన మన్యస్వానమదేన మన్యస్వాసరస్వదేన మన్యస్వా దేవతవిధ పృషభ. ఓం మతో దేవావందనాగితో విష్ణుర్విచక్రమే పృథివ్యా సప్తధామ విస్వాహ. ఇదం విష్ణుర్విచక్రమే త్రేధానత దేవతం సమూఢమస్య భాగం స్వాహ. త్రేణి పదా విచక్రమే విష్ణుర్గోపాదాభ్యः తతో ధర్మాణి ధారయన్ స్వాహ. విష్ణాకర్మాణ పుష్కతగతో వృతాని పుష్పసే ఇంద్రస్య గా స్వాహ. తద్విష్ణోః పరమం పదకం దదాభిషంతు శౌరయः దివేవ చక్షురాత తగ్గు స్వాహ. తద్విప్రాశో పంచమో జాగృవాగం దశమిందదే విష్ణార్యత్ పరమం పదగ్గు స్వాహ. ఓం భూ స్వాహ, ఓం భూ స్వాహ, ఓం శుభ స్వాహ, ఓం భూర్భువస్వ స్వాహ. అతిథేన్వమగ్గుస్థానమదేన్వమగ్గుస్థాః సరస్వతేన్వమగ్గుస్థాః దేవతవిధ ప్రాసాభిः ప్రాణానాయం స్మృతితో శ్రీనివాసస్వామినः వైవాహికోత్సకర్మాంగం ఔపాసనాఖ్య ఉపరిట్టాదంత హోమం కరిష్యేతి తేన మన్యస్మానమదేన మన్యస్మా సరస్వతేన మన్యస్మా దేవతవిధ ప్రసుమ యదస్య కర్మణోత్పరీరిచం విద్వాన్యో నిభిహాకరం అగ్నిషట్ విద్వాన్ సర్వజ్ఞ సుగతం కరోతు స్వాహ. అగ్నిజే హృదావుదేనాం కామానాకుం సముద్రే స్వాహ. అగ్నయే స్వాహ, అగ్నినాదాయ స్వాహ, అగ్నేనపతికే స్వాహ, ప్రజాపతికే స్వాహ, ఇంద్రాయ స్వాహ, విశ్వేభ్యో దేవేభ్య స్వాహ, సర్వాభ్యో దేవతాభ్య స్వాహ. సర్వత్రైవాదిష్టకం సర్వత్రైవానాదిష్టం దైవతముష్మే స్వాహ. అగ్నయే కృతే స్వాహ, వాస్తుపతే నమో వాస్తుపతికే స్వాహ. యన్మ ఆత్మాభూదగ్నితత్పునరాగ జాతవేదామచరుణి స్వాహ. పునరగ్నిచక్షురదాన్ పునరేంద్రో బృహస్పతి పునర్మేడ్వాయుమాచక్షరాదిత్యమక్షో స్వాహ. ఇష్టేభ్య స్వాహ, వషడనిష్టేభ్య స్వాహ, బేజురుత్యై స్వాహ, నిష్కృత్యై స్వాహ, దౌరాధ్యై స్వాహ, దైవీభ్య స్వాహ, తనూభ్య స్వాహ, సమృద్ధ్యై స్వాహ, సర్వసమృద్ధ్యై స్వాహ. ఏదో సేమహి స్వాహ. సమితిసే తేజోసే తేజోమయదే స్వాహ. యమస్య they మృత్యోర్భవాయ స్వాహ. సోమస్య దేమ చిత్తం మే వాయు స్వాహ. వాజోర్ధిమహి ప్రాణాన్ మే వాయు స్వాహ. బ్రహ్మణో ధీమహి బుద్ధిం మే వాయు స్వాహ. సప్తదే అగ్నే సమిత సప్త జిహ్వా సప్త ఋషిగ సప్త దామ ప్రియాణి సప్త హోత్రా తదాత్మా జంత సప్త జోనే జాత్మన స్వాహ కృతేన స్వాహ. అగ్నిర్భుక్త స్వాహ, వేదర్భుక్త స్వాహ, జౌర్భుక్త స్వాహ. అగ్నిర్జీర్ణం వేదిర్జీర్ణం జౌర్జీర్ణం పృథివీ జీర్ణం గోజాత్ర దేవజీర్ణం స్వాహ. రుదదాన విద్మానుట్టభృతేన పూర్ణమాహుతింజోమి మనసా ప్రజాపతయే స్వాహ. ఆద్యశేషం ఇంద్రాజోమి స్వాహ. అగ్నిసుప్యదో వేదసుప్యదో జ్యోత్సుప్యదో ప్రవేశుప్యదో బ్రహ్మాద్యా సుప్యంత అదితేన్వమగ్గుస్థానమదేన్వమగ్గుస్థాదరస్వదేన్వమగ్గుస్థాహ దేవతవిద ప్రాసావీః ఆవాగ దేవతాభ్యనువిదా గమనార్థం క్షమాయ పునరాగమనాయ చ పవిత్రమసు పవిత్రమే భోజా స్వాహ. సర్వమసు సర్వం మే భోజా స్వాహ. అక్షతమక్షత్యే జుహోమి అక్షతమామే శ్రేష్టాం ప్రాచ్యాం దక్షిణాజాం ఉదరాజాం ఉదీచాం ఊర్ధ్వాజాం ఉదరాజామార్జయంతాం పశ్చిమత పరదిమపనజా. सर्वान् परिसमोह्य गन्ध्रीं विसृज्याभिः प्रोक्ष्य आप्यायन्तामिति जुहोति। आप्यायन्तामापवोषधयो मृतामृषस्वदतो नो वृट्टमेरय स्वाहा। शुद्ध्यन्तान् देवसदनगुं शुद्ध्यन्तान् देवसदनम्। भूतिस्मातेर्लभते नित्यगुं सर्वयज्ञकृतं भवेत्। अग्निर्भारतजोर्भूतिः आदित्यः सोमो नमः। त्रजाजुषं जमदग्ने कश्यपस्य त्रजाजुषं यद्देवानां त्रजाजुषं तन्मे अस्तु त्रजाजुषं। दीर्घायुत्वाय बलाय सदाय सदं च वर्तसे त्रजाजुषं वा भोजिष्ठामजोपस्थानभोर्जे ददातन योगत्सुपदमोरदत्तस्य बाधकतेनः उषदेव मातरः तस्मा अरङ्गमामव तस्य त्रजाजुषन्वदा आपो जनयदा जनः। మంత్రహీనం క్రియాహీనం భక్తిహీనం కృతాసనాయత్కృతంతు మయా దేవా పరిపూర్ణస్వదస్తు ప్రాయశ్చిత్తాని శేషాను హోమకర్మాజమాన why తాని శేషాని శేషేణ శ్రీకృష్ణాస్ఫురణం ముదం కాయేన వాచ మనసేంద్రియవా బుద్ధాత్మనా వా ప్రకృతే స్వభావాత్ కరోమి యద్ద సకలం రస్మై శ్రీమన్నారాయణాయ సమర్పయామి. బ్రహ్మణే నమః సోమాయ నమః. పునర్పాదర్ఘ్యం సమర్పయామి. బ్రహ్మణే నమః సోమాయ నమః. యదా శుభనార్థం క్షేమాయ పునరాగమనాయ చ అగ్నిపురుషాయ నమః. ఆద్యోపహార నివేదయామి. ఆద్యోపహారం సమర్పయామి. తత్సబ్రహ్మార్పితమస్తు. సర్వం శ్రీ భూమినీలా సమేత శ్రీ శ్రీనివాసార్పితమస్తు. ओम नमो वेंकटेशाय। भगवान श्री वेंकटेश्वर स्वामी के परम पवित्र कल्याणोत्सव में यह वैवाहिक होमम संपन्न हुआ। इसमें पूर्णाहुति दी गई। सभी आह्वान किए गए देव देवताओं को उनके उनके हव्य प्रदान करके ससम्मान विदा किया गया। अब भगवान के गले में पहनी हुई पुष्पमाला को दोनों माताओं को बारी बारी पहनाया जाएगा। उसके पश्चात दोनों माताओं को भगवान के अगल बगल ला करके स्थित किया जाएगा और हमें भगवान अपनी दोनों वधुओं के साथ दर्शन देंगे। अभी अलग-अलग सिंहासनों में विराजमान हैं माताएं और भगवान। अब पुष्पमाला अंतरण के बाद वे दोनों माताएं भगवान के अगल-बगल में स्थित रहेंगी। उन्हें लाया जाएगा अर्चक स्वामियों द्वारा। यह परम पवित्र विवाह हमारे जगत पिता, जगत के संचालक भगवान विष्णु के अवतार एवं परब्रह्म श्री वेंकटेश्वर स्वामी बालाजी का विवाह माता श्रीदेवी एवं माता भूदेवी के साथ संपन्न हुआ। देखिए ममत्व से भरी हुई माताओं का सुंदर स्वरूप। हम सब पर ममता बिखेरने के लिए वे सदा तत्पर रहती हैं, लेकिन भगवान की और माताओं की एक ही अपेक्षा हमसे यह है कि हम पूर्ण भक्ति, श्रद्धा, आस्था, विश्वास के साथ कृतज्ञ भाव से समर्पित हों उनके चरणों में। ये देखिए भक्तों के मुखों पर हम भक्ति, श्रद्धा, आस्था, विश्वास, कृतज्ञता के भाव से समर्पण देख रहे हैं। वे सांसारिक कामनाओं को भूल करके इस क्षण भगवान के इस परम पवित्र कल्याणोत्सव में अभिभूत हैं। वे उनका पूरा मन आनंदित है, सब देख रहे हैं। यही भगवान चाहते हैं, यही भगवान हमसे अपेक्षा करते हैं। वे सदा तैयार हैं हमें सदा सदा के लिए आनंदित कर देने के लिए। हमें इस पुण्य अवसर का लाभ उठाना चाहिए और भगवान के चरणों में। పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పేరు కళా జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరు కళా జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పెట్టనే పెద్ద తురుము పెండ్లి కూతురు, నేడే పెట్టడు చీరలు గట్టే పెండ్లి కూతురు. పెట్టనే పెద్ద తురుము పెండ్లి కూతురు, నేడే పెట్టడు చీరలు గట్టే పెండ్లి కూతురు. గట్టిగా వెంకటపతి కౌగిటను, గట్టిగా వెంకటపతి కౌగిటను, వడివెట్టిన నిధానమైన పెండ్లి కూతురు. గట్టిగా వెంకటపతి కౌగిటను, వడివెట్టిన నిధానమైన పెండ్లి కూతురు. विना वेङ्कटेशं ननाथो ननाथः, सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद, प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।